అంతలే అంతలే అమ్మవారు కనిపిస్తుంది कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो प्रचोदयात् हिरण्यवर्णां धरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः शिवामहावः जातवेदो लक्ष्मीमनवगामिनीः यस्यां हिरण्यं विन्देयं गामत्वं पुरुषानहम् अश्वपूर्वां ददमद्यामस्तिनादं प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी श्रुता कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं सुप्तां दर्शयन्तीं पद्मे स्थितां तद्भवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्ठामदारां तां पद्मनेभीं शरणमहं प्रपद्ये सुतरतितरते नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्य विरति दुर्गा विश्वाः भूष्टवृत्ते बहुलाल गुरुवे बबालोकायतनयाय संयोः विश्वानिनो दुर्गाः जातवेदस्मिन् धन्ननावा सुरितादिपरिधि अग्ने अत्र वन्मनसा गृणानोस्माकं भोज्यपिता तनूनाः प्रदनादिजगुं सहमानवुग्रमग्निगुं हवेम परमात्तदस्ता आदो सनः परिषदति दुर्गा विश्वाक्षामद्देवो अतिदुरितात्यग्निः कृष्णोषिकमेभ्यो अध्वरेषु शनास्तपोता नव्यस्तसस्ति स्वाञ्चाग्ने धर्मं दुर्दयस्वा अस्मभ्यश्च शोभागमाय विश्वा गोविर्जिष्ठमयिषो निषत्सन्तवे इन्द्रविष्णो प्रणसञ्चरेम नागस्य पृष्ठमहि संवसानो वैष्णवीं लोकक्षमादियन्ता कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो भुवने प्रचोदयात् श्रीर्वत्यस्वमायि स्वमरो दिवाविभाज्यो भामगुण्मय्यते धान्यं धनं पशुं बहुपुत्रलाभं सहस्रं दीर्घमायुः अभीष्टश्री इदमानस्य अनुग्रहदायका प्रसादबलसिद्धिरस्तु भद्रं कर्णे विस्मृणयाम देवाः भद्रं पश्येमास्तवीर्यचित्रा श्रीरङ्गैः स्वस्तिभागं स्वधनोभिः विषेम देवहि कन्यदायुः स्वस्ति न इन्द्रो रुद्रश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अनिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः भीष्टश्रीनानाविधालङ्कारपूजिता हरिद्रागन्ध हरिद्रा कुङ्कुमं दर्शयामि रक्तवर्णौ रक्तपुष्पौ रक्तमाल्याम्भरधरौ रक्तक्षत्रध्वजकटाकाशशोभितौ मेरुं प्रदक्षिणे गुरुबाणौ अस्मै पुत्रपरिवारसमेतौ अस्मिन् ग्रहमण्डले मध्ये मत्सुराकारमण्डले गोधुमधान्यस्योपरि सप्तास्वरदानुग्रहप्रसादफलसिद्धिरस्तु इष्टकाम्यतार्थ कुङ्कुमवर्णानुग्रहप्रसादफलसिद्धिरस्तु मनोभीष्टदेवताभ्यो नमो नमैः आकर्ष आकर्ष अनुकूलं प्रयच्छ प्रयच्छ प्रतिकूलं नाशय नाशय सम्मतो वर्धय वर्धय सर्वत्र विजयं प्रयच्छ प्रयच्छ ॐ श्रीं ह्रीं क्लीं ग्लौं ग्लं गङ्गणपतये वरवरदानुग्रह प्रसादफलसिद्धिरस्तु इष्टकाम्यतार्थ श्री द्रौपदी देवी अनुग्रह प्रसादफलसिद्धिरस्तु नानाविधालङ्कार इष्टकाम्यतार्थ श्री रक्तवर्णानुग्रह देवताभ्यो नमो नमैः सुप्रीतः सुप्रसन्नो वरदो भूत्वाः गन्धद्वारां दुरादविकां नित्यपुष्टां गलेक्षणीम् ईश्वरीकुं सर्वभूतानां तामिहोपह्वये श्रियं श्रीगन्धानि धारयामि आयनेते पुरायणे दूर्वा आरोहन्तपुष्पणीः तथास्य पुण्डरीः तान् समुद्रस्य गृहाय मे अलङ्कारिकचन्दनं समर्पयामि मनोवीक्षसङ्कल्पितेन अभिषेकास्य गन्धानि धारयामि भावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं ततोऽद्यामगुं हिरण्मयम्
अनेन ब्रह्मविदोमयम् इदं ब्रह्म पुरीमहि यविद्याः यमो राजाः प्रभुनाति पुनादिमां जातवेदसां मूर्धयन्त्यामुनादु ॐ सहना भवतु सहनो पुनक्तु सह वीर्यं करवावहै तेजस्विनामदीपमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः मनोभीष्ट अनुग्रह प्रसाद फलसिद्धिरस्तु। సమిధులు అంటారు ఇవి. ఈ సమిధులు ఎవరైతే వేస్తారో మనసులో ఉండేటువంటి కర్మలన్నీ కూడా దగ్ధం అయిపోవాలి, కాలిపోవాలి అంటే ఆరోగ్యం కావచ్చు, ఆలోచన కావచ్చు, అన్నీ కూడా దగ్ధం చేసుకుంటాం. ఇప్పుడు ఇవన్నీ వెళ్ళిపోవాలి, నాలో ఉండేటువంటి కర్మలన్నీ వెళ్ళిపోవాలని అనుకొని రెండు लोकाभिरामं श्रीरामं भुजो भुजो नमाम्यहम् अग्निमीले पुरोहितं यज्ञस्याधेवमूर्तिजं होतारं रत्मधातामं रथेत्वोर्जेत्वा वायुवस्तो वायुवस्तो देवो वस्यविता प्राक्षयतु क्षेत्रमाजकर्मणे अग्न आयुवीतये वृणानो अव्यदातये उतोतादिश्युपर्यति तन्नो देवीरविश्वय आपो भवन्तु वीतये संयोरविश्वापन्तुनः अपादर्शपूर्णमासव्याह्यास्यामः प्रातरग्निहोत्रं भूत्वा अन्यमाहवनीयं वनीजा अग्ने संभात दाति पुतुरुषोग्नप्रवेति सद्दिश्यर्धां मेधां मयि मेधां मयि प्रजां मयीन्द्रियन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो ब्राशो ददातु अग्नये नमः मन्त्रहीनं त्रयाहीनं भक्तिहीनं ददातु न यत्पूजितं मया देव परिपूर्णं तदस्तु ते अनया ज्ञानमावात्मकदेवता षोडशोपचार अनयात् पूजनं च करिष्ये इष्टकां यदार्थ यजमानस्य अनुग्रहदायका प्रसादफलसिद्धिरस्तु। चञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे शौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दर्ता च मे श्रेमश्च मे तुतिश्च मे विश्वञ्च मे संयुक्त मे ज्ञात्रञ्च मे शूश्च मे प्रसूश्च मे श्रीलञ्च मे लयश्च ममृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे अनमित्रञ्च मे भयञ्च मे शुकञ्च मे शयनञ्च मे सुचाच मे सुगिनञ्च मे ओम शांति शांति शांति। తొందరపడద్దు, అందరూ వేసినప్పుడు వేద్దులే. అందరూ కూడా లోక కళ్యాణార్థమైనటువంటి సకల ఆయురారోగ్యాలు కలిగి ఉండాలనేసి మనస్ఫూర్తిగా కోరుకొని 3 సార్లు ప్రదక్షిణ చేసి ఆ హోమ సమిధులని అందులో వేసి నమస్కారం చేసుకోండి. యజ్ఞాయ నమః అనుకుని నమస్కారం చేసుకోండి.
श्रीतः सुप्रसन्नो वरदो भवन्तु। जय बोलो द्रौपदम्म वारिकी जय। ఇక్కడికి వచ్చిన వాళ్ళందరికీ పేరు పేరున కృతజ్ఞతలు తెలుపుకుంటున్నాం. ఇది ప్రతి సంవత్సరము దేవి నవరాత్రుల కార్యక్రమాన్ని మనం కొనసాగించుకున్నాం. కొన్ని కృష్ణమూర్తి సార్ గారి మనముడు ఒక పాట పాడతారు. నమస్తే నరసింహాయ నమస్తే నరసింహాయ నమస్తే నరసింహాయ నమస్తే నరసింహాయ जय।